योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यम्। अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। ओम शांतिः शांतिः शांतिः। परमश्रद्धेयाः परमपूज्याः अनवरतस्मरणीयाः प्रभासतीर्थस्य अधिष्ठातारः प्रथमज्योतिर्लिङ्गाः भगवन्तः श्री सोमनाथचरणाः, भगवन्तः रसराजप्रभवः, भगवन्तः पुराणपुरुषोत्तमाः, अस्माकं सद्गुरवः पूज्याः गुरवः तथा च शास्त्रप्रणयिनः विद्याव्यासंगिनः श्रवणभक्तिनिष्ठाः संस्कृतभाषानुरागिणः सद्ग्रन्थं सेवमानाः भवन्तः सर्वेऽपि सज्जनाः स्वजनाश्च। भगवतः पुराणपुरुषोत्तमस्य कृपाप्रसादेन विभोरवात्सल्येन अद्य पुनरेकवारम् अस्माभिः चैत्रमासे शुक्लपक्षे चतुर्दश्यां भृगुवासरे एतदनुसारम् एप्रिल मासस्य 11 दिनाङ्के 25-उत्तर-द्विसहस्रतमे वर्षे विद्याव्यासंगं कर्तुं शास्त्रचर्चां कर्तुं भगवत्पादानां वाणीं गातुं श्रोतुं च अस्माभिः अवसरः सम्प्राप्तः। इदमस्ति अस्माकं सर्वेषां परमं सौभाग्यम्। अत्रावसरे भवत्सु विराजमानं परमात्मानं नत्वा भवतां सर्वेषां स्वागतं च कृत्वा पुनरेकवारं वयं मङ्गलाचरणपूर्वकम् एतस्य विवेकचूडामणि ग्रन्थस्य मिलित्वा आश्रयं कुर्मः, संवादं कुर्मः। सर्ववेदान्तसिद्धान्तगोचरं तमगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्। तर्हि ब्रह्मतत्त्वमसि भावयात्मनि इति विषयमादाय दशभिर्श्लोकैः भगवत्पादैः ध्यान साधना प्रकरणं निरूपितं। यत्र अस्माभिः केन मार्गेण आत्मोन्नतिः साधनीया, किं च अस्माकं परमं लक्ष्यं तत् स्वानुभवं कर्तुं भगवत्पादैः इदमेकं प्रकरणं प्रदत्तम्। विवेकचूडामणौ त्रिविधाः विषयाः सन्ति। एकः विषयः अस्ति विवेकस्य। विवेकस्य अर्थात् किं? तर्हि किं सत्यं किम् असत्यम्, एतस्य ज्ञानम् अर्थात् विवेकः। आत्मानात्मतत्त्वम्, आत्मतत्त्वम् अनात्मतत्त्वम् इति द्विविधं तत्त्वम्। एतस्मिन् विषये एकं प्रकरणं वर्तते। विवेकचूडामणौ यावन्तः विषयाः सन्ति ते सर्वेपि विषयाः त्रिषु भागेषु विभक्ताः सन्ति। तत्र एकः भागः अस्ति विवेकस्य, द्वितीयः भागः अस्ति स्वानुभवस्य, एवं च तृतीयः भागः अस्ति ब्रह्मात्मनि स्थितिः। एवं प्रकारेण अत्र त्रयः भागाः निरूपिताः सन्ति।
विवेकचूडामणि इति ग्रन्थस्य यस्य प्रकरणस्य अभ्यासः क्रियते तत्र अस्माभिः सावधानेन निर्णयः कर्तव्यः भवति यदिदं प्रकरणम् एतेषु त्रिषु भागेषु कस्मिन् भागे आगच्छति। विवेकप्रकरणे आगच्छति, स्वानुभवप्रकरणे आगच्छति वा ब्रह्मतत्त्व मध्ये अस्माकं स्थितिः इत्यस्मिन् विषये आगच्छति। तर्हि विवेकचूडामणौ येषां येषां महानुभावानां तत्त्वचिन्तनमस्ति ते सर्वेपि कथयन्ति ध्यानसाधना प्रकरणं स्वानुभवप्रकरणं वर्तते। एतस्य प्रकरणस्य अस्माभिः कश्चित् विशिष्टः अनुभवः कर्तव्यः भवति, प्राप्तव्यः भवति। यथा दशभिर्श्लोकैः ब्रह्मतत्त्वमसि भावयात्मनि ब्रह्मतत्त्वमसि भावयात्मनि इति ध्रुवपङ्क्त्या भगवत्पादैः यत् निरूपितम् इतः परं तस्य फलश्रुतिः अत्र तैः प्रतिपादिता वर्तते। उक्तमर्थमिममात्मनि स्वयं भावयेत् प्रथितयुक्तिभिर्धिया संशयादिरहितं कराम्बुवत् तेन तत्त्वनिगमो भविष्यति। एवं प्रकारेण फलश्रुति विषयकः अयं श्लोकः रथोद्धता छन्दसि एव वर्तते। आदौ एतस्य पदच्छेदः उक्तम् अर्थम् इमम् आत्मनि स्वयं भावयेत् प्रथित युक्तिभिः धिया संशयादिरहितं कराम्बुवत् तेन तत्त्वनिगमः भविष्यति। तेन तत्त्वनिगमः भविष्यति इति पदच्छेदः। तर्हि अत्र यदा यत्र श्रुतिप्रमाणं भवति तदा तत्र तर्कः न कर्तव्यः। यदि तर्कः क्रियते चेत् सुतर्कः कर्तव्यः, कुतर्कः न कर्तव्यः। यथा शिवमहिम्न स्तोत्रे उक्तं कुतर्कोऽयं कांश्चिन् मुखरयति मोहाय जगतः। तर्कः कर्तव्यः किन्तु सुतर्कः। जिज्ञासुना तर्कः कर्तव्यः। अहं जिज्ञासु अस्मि, यावत् कालपर्यन्तं मम चित्ते सन्तोषः न भवति तावत् कालपर्यन्तम् एतस्य विषयस्य मया संवादः कर्तव्यः अस्ति, तावत् कालपर्यन्तं चर्चां कर्तुम् अवसरः वर्तते। यथा स्वामी विवेकानन्दः श्री रामकृष्ण परमहंसेन सह संवादम् अकरोत्, किन्तु मध्ये मध्ये तर्कः अपि कृतः। तर्केण यदा समाधानं प्राप्तं पश्चात् तत्र मौनात्मकः संवादः आसीत्। तर्हि अत्र उक्तं यत्र श्रुतिप्रमाणं भवति, श्रुतिप्रमाणं नाम वेदप्रमाणं, तर्हि तत्र तर्कः कर्तव्यः, सुतर्कः कर्तव्यः, किन्तु समाधानं लब्ध्वा पुनः तत्र शास्त्रार्थः न कर्तव्यः। अत्र अस्माभिः इदमपि श्रूयते, शुश्रूषा श्रवणं चैव ग्रहणं धारणं तथा ऊहापोहोर्थ विज्ञानं तत्त्वज्ञानं च धीगुणाः। बुद्धेः केचन गुणाः सन्ति। के गुणाः सन्ति? तर्हि शुश्रूषा। अयं श्लोकः पूर्वम् अस्माभिः चर्चितः वर्तते, किन्तु अत्र एकः शब्दः अस्ति ऊहापोह, अर्थात् तर्केण सह, संवादेन सह, चर्चया यावत् समाधानं न प्राप्यते तावत् संवादः कर्तव्यः, तर्कः कर्तव्यः, एकः पक्षः उपस्थापनीयः,
पूर्वपक्षः कः उत्तरपक्षः कः अत्र कथनस्य तात्पर्यं किम् इदं कया रीत्या सिद्धं भवति एतदर्थम् अन्यानि कानि उदाहरणानि प्रमाणानि सन्ति एतस्मिन् विषये मुक्तकण्ठेन चर्चां कर्तुम् अवसरः अस्ति किन्तु कुतर्कः अत्र वर्ज्यः कुतर्कस्य स्थानं नास्ति तर्हि अत्र उक्तम् एतस्मिन् दार्शनिके ग्रन्थे ये सिद्धान्ताः निरूपिताः सन्ति ते सर्वेपि सिद्धान्ताः श्रुतितर्केण समाधानं कर्तुं सक्षमाः सन्ति अत्र श्रुतिप्रमाणानि प्रदातुं शक्यन्ते तर्हि वेदाश्रीकृष्णवाक्यानि ब्रह्मसूत्राणि चैव हि समाधिभाषा व्यासस्य प्रमाणं तत् चतुष्टयमिति तत्त्वार्थदीपनिबन्धे आचार्यचरणैः यदुक्तं वर्तते तेनाधारेण प्रथमं प्रमाणमस्ति श्रुतिः वेदाः तर्हि वेदप्रमाणैः ध्यानसाधनाप्रकरणे यत् सत्यं निरूपितमस्ति तस्य सत्यस्य स्थापना अस्माभिः स्वचेतसी कर्तव्या वर्तते इदं सत्यम् अस्माभिः अवगन्तव्यमस्ति किन्तु स्वचेतसी स्थापनीयं वर्तते एते ये 10 श्लोकाः सन्ति ते 10 श्लोकाः शास्त्रार्थं कर्तुं न सन्ति अनुभूतिं कर्तुं सन्ति किन्तु तथापि एतेषां 10 श्लोकानां श्रुतिप्रमाणपुरस्सरं ज्ञानं यदि प्राप्यते शास्त्रार्थः यदि क्रियते संवादः यदि क्रियते तर्क उपस्थापनं वा तर्कोपासनं क्रियते चेत् भवितुमर्हति किन्तु बुद्ध्याः यत् कार्यमस्ति तदत्र संकीर्णितं कार्यं किमुक्तं तर्हि अत्र उक्तं भावयेत् प्रथितयुक्तिभिर्धिया यथा कथमपि विविधाभिः युक्तिभिः अस्माकं बुद्धिः अस्माकं हृदि स्थिरा भवेत् तादृशः आयासः कर्तव्यः तर्कः इति कस्य विषयः बुद्ध्याः तर्हि तर्कस्य उपशमनं कदा भवति यदा बुद्धिः स्वकार्यं त्यजति अर्थात् बुद्धिः तर्कं न उपस्थापयति तदा विरामः भवति तर्हि तदर्थं किं कर्तव्यं तर्हि अत्र उक्तं विविधाभिः युक्तिभिः अस्माकं बुद्धिः अस्माकं हृदि स्थिरा भवेत् तादृशं ध्यानं कर्तव्यम् अत्र एकः महत्वपूर्णः विषयः वर्तते आत्मनः ध्यानात् पूर्वं परब्रह्मणः परमात्मनः ध्यानात् पूर्वं बुद्ध्याः ध्यानं कृत्वा सा बुद्धि विवेकसम्पन्ना सञ्जाता इति कृत्वा एव अत्र प्रथमं प्रकरणं दत्तं वर्तते विवेकप्रकरणं विवेकबुद्ध्या निर्णयः कर्तव्यः भवति तर्हि बुद्धिः विवेकं करोति वा बुद्ध्यां विवेकः जागृतः भवति पश्चात् बुद्धिः कदापि तर्कं न करिष्यति चेत् इयं बुद्धिः चेतसि स्थिरा भविष्यति यदा चेतसि स्थिरा भविष्यति तदा यस्य कस्यापि विषयस्य ध्यानं कर्तुं सहायता भविष्यति तर्हि यदा यदा ध्यानं धर्तव्यमस्ति तदा तदा सर्वप्रथमं किं कर्तव्यं भवति इति एकः मार्गः अत्र दर्शितः सः मार्गः कः तर्हि अत्र उक्तं प्रथमं तु अस्माकं तर्कपूर्णा बुद्धिः हृदि स्थिरा भवेत् तदर्थं विविधाः उपायाः कर्तव्याः भविष्यन्ति अत्र उक्तं विविधाभिः युक्तिभिः अर्थात् विविधैः उपायैः इयं बुद्धिः स्थिरा भवेत् इति कृत्वा भगवद्गीतायां भगवान् श्रीकृष्णः वारं वारम् अर्जुनं कथयति वा वारं वारम् अर्जुनाय कथयति
किं कथयति? मय्येव मन आधत्स्व मयि बुद्धिं निवेशय निवशिष्यसि मय्येव अत ऊर्ध्वं न संशयः। तदानीं तव ऊर्ध्वगति भविष्यति यदा तव मनः एवं च यदा तव बुद्धिः मयि मनः स्थिरं बुद्धि स्थिरा भविष्यति तदा तव ऊर्ध्व यात्रा भविष्यति। इयं मतिः इयं बुद्धिः अस्माभिः विचार्यते तादृशी सरला सहजा नास्ति। सर्वेपि विचारयन्ति अहं बुद्धिमान् अस्मि, कोऽन्योऽस्ति सदृशो मया, मादृशः अन्यः जनः कः वर्तते भूतले। एवं प्रकारेण बुद्धिः विचारयति। अतः शास्त्रेषु पुराणेषु सद्ग्रन्थेषु यदा यदा यत्र यत्र अवसरः प्राप्तः भक्तैः तत्र तत्र सर्वप्रथमं किं कृतं? मनः समर्पितं, बुद्धिः समर्पिता। अतएव श्रीमद्भागवत महापुराणे प्रथमस्कन्धे नवमेऽध्याये श्री भीष्मः कथयति इति मतिरुपकल्पिता वितृष्णा भगवति सात्वत पुंगवे विभुम्नि। अत्रापि तैः इति मति इति अत्र मतिः मया समर्प्यते। कीदृशी मतिः? वितृष्णा अर्थात तृष्णा रहिता इच्छा रहिता बुद्धिः मया समर्प्यते। यदा बुद्ध्याः समर्पणं भवति, बुद्ध्या समर्पणं भवति इति न, ध्यानेन शृण्वन्तु, अत्र तृतीया नास्ति षष्ठी अस्ति। बुद्ध्या समर्पणं न कर्तव्यं, बुद्ध्याः समर्पणं कर्तव्यम्। तदा किं भविष्यति? तदा शरणागतिः स्थिरा भविष्यति, तदा शरणागतिः दृढा भविष्यति। यस्य कस्यापि भक्तस्य चरित्रं पठन्तु, यत्र यत्र भगवान् प्रसन्नः सञ्जातः तत्र तत्र पश्यन्तु। बुद्ध्याः प्रयोगः न कृतः भक्तैः, हृदयस्य प्रयोगः कृतः। बुद्ध्याः प्रयोगेण व्यवसायः भवति, बुद्ध्याः प्रयोगेण भगवत्प्राप्तिः न भवति। अतः सन्मार्गे, भगवत् मार्गे, शास्त्र मार्गे बुद्ध्याः आवश्यकता नास्ति, भावनायाः आवश्यकता अस्ति, भावुकतायाः आवश्यकता अस्ति, संवेदनशीलतायाः आवश्यकता भवति। एवं च एतत् सर्वं बुद्ध्याः पार्श्वे नास्ति, हृदयस्य सविधे वर्तते। अतः अस्माभिः सावधानेन भाव्यम्। भगवत् कृपया यदा यदा यत्र यत्र भगवत् भक्तिः कर्तव्या अस्ति, एतादृशाः सिद्धान्ताः यत्र यत्र निरूपिताः सन्ति तत्र तत्र कतिपय पदार्थानां कतिपय वस्तूनां व्यतिहारः एव कृतः वर्तते, व्यतिरेकः एव कृतः वर्तते, विरोधः एव कृतः वर्तते, त्यागः एव कृतः वर्तते। व्याधस्याचरणं ध्रुवस्य च वयो विद्या गजेन्द्रस्य का कुब्जायाः किमु नाम रूपमधिकं किं तत्सुदाम्नो धनं को वंशो विदुरस्य यादवपते रुद्रस्य किं पौरुषं भक्त्या तुष्यति केवलं न च गुणैः भक्तिप्रियो माधवः। अत्रापि उक्तम् आचरणेन भगवान् मिलति इति न, वयः भवति चेत् भगवान् मिलति इति न, विद्यया परमात्मा मिलति इति न, धनेन परमात्मा मिलति इति न, रूपेण परमात्मा मिलति इति न, उत्तम वंशे जन्म ग्रहणेन परमात्मा मिलति इति न, किन्तु पुरुषार्थेन पराक्रमेण उद्यमेन उद्योगेन परमात्मा मिलति इति न, उत्तमैः गुणैः परमात्मा मिलति इति न, किन्तु यत्र यत्र परमात्मनः संप्राप्ति सन्निधिः येन येन संप्राप्ता तत्र तत्र तस्य हृदयेन समर्पणमस्ति। भक्तानां चरित्रं यदा अस्माभिः पठ्यते
बहु सावधानतया पठ्यते श्रूयते तदानीमिदं ज्ञातुं शक्यते यत् तैः बुद्ध्याः प्रयोगः न कृतः अपि तु हृदयस्य प्रयोगः कृतः। कारणं भक्तिप्रियो माधवः। माधवः भगवान् श्रीकृष्णः रसराजप्रभुः भक्तिप्रियः अस्ति, बुद्धिप्रियः नास्ति, तर्कप्रियः नास्ति, व्यवसायप्रियः नास्ति, गुणप्रियः नास्ति। किन्तु बुद्ध्या समर्पणमस्ति वा न बुद्ध्याः समर्पणमस्ति वा न इति पश्यति सः। इति कृत्वा अत्र उक्तं यत् बुद्ध्याः समर्पणं तेन कार्यं भविष्यति। इयं बुद्धिः यदा अस्माकं चित्ते स्थिरा भवति तदा ध्यानं लगति, तदा ध्यानं भवति। अतः सर्वप्रथमं किं कर्तव्यम्? अस्माकं मनः, अस्माकं बुद्धिः, अस्माकं हृदि स्थिरं भवेत्, स्थिरा भवेत्। मनः स्थिरं भवेत्, बुद्धिः स्थिरा भवेत्। पश्चात् ध्यान मार्गस्य प्रारम्भः भवति। अतः शास्त्रेषु उक्तं वर्तते, महापुरुषाणां मुखात् इदं वचनं श्रुतमस्ति, महत्वपूर्णं वचनमस्ति, सावधानेन शृण्वन्तु। संसारे बुद्ध्याः प्रयोगः, अध्यात्म मार्गे हृदयस्य प्रयोगः कर्तव्यः। संसारे आवश्यकता भवति बुद्ध्याः प्रयोगः कर्तव्यः इति। प्रयोगं कर्तुम् आवश्यकता, बुद्ध्याः प्रयोगः कर्तव्यः, व्यवसायात्मिका बुद्धिः। किन्तु संसारे प्रयोगः कर्तव्यः। मन्दिरं गत्वा ध्यानं कृत्वा साधनां कृत्वा शास्त्राणि पठितुं बुद्ध्याः प्रयोगः न कर्तव्यः। भावजगतः प्रयोगः कर्तव्यः, हृदयस्य प्रयोगः कर्तव्यः। यैः भक्तैः हृदयस्य प्रयोगः कृतः एवं च बुद्ध्याः प्रयोगः न कृतः तदानीं काचित् अनुभूतिः सम्प्राप्ता। एवमेव अनुभूतिः न भवति। तदर्थं बुद्ध्याः समर्पणं, बुद्ध्या समर्पणमिति न। पुनरेकवारं कथयामि, अद्य इदं वाक्यं दृढं कर्तुम् अवसरः अस्ति। बुद्ध्या समर्पणं न कर्तव्यं, बहु बुद्धिपूर्वकं समर्पणं कृतं, किन्तु तत्रापि कापट्यं भवति। यथा महाभारते दुर्योधनस्य समर्पणमासीत् कर्णं प्रति, किन्तु बुद्ध्या समर्पणमासीत्। अग्रे गत्वा कर्णस्य विद्यायाः, शस्त्रविद्यायाः, धनुर्विद्यायाः लाभः दुर्योधनेन प्राप्तव्यः आसीत् इति कृत्वा कपटपूर्णं तत् समर्पणमासीत्। अतः बुद्ध्या समर्पणं न, बुद्ध्याः एव समर्पणं, बुद्धेः एव समर्पणं। यथा भीष्म पितामहेन उक्तम्, इतिमतिरुपकल्पिता वितृष्णा भगवति सात्वत पुंगवे विभुम्नि। मम बुद्ध्याः समर्पणं करोमि। इयं मम अन्तिमा अवस्था वर्तते, अन्तिमा स्तुतिः अस्ति, जीवनस्य अन्तिमः भागः अस्ति। तस्मिन् समयेपि यदि बुद्धिः मध्ये आगच्छति चेत् कीदृशं समर्पणं तत्? अस्यां परंपरायाम् इयं परंपरा एव कथयति। इयं परंपरा नाम अध्यात्म परंपरा, गुरु शिष्य परंपरा, शास्त्र परंपरा। अत्र यैः महानुभावैः किमपि उत्तमं कृत्वा जगते प्रदत्तं तर्हि तत्र हृदयस्यैव प्रयोगः वर्तते, न तु बुद्धेः प्रयोगः। भगवत्पादैः 4 शिष्याः सम्प्राप्ताः। तेषां शिष्याणां समर्पणं, केन समर्पणं? मनसा समर्पणं, बुद्ध्या समर्पणं न, बुद्धेः समर्पणं। यदा पूर्णं समर्पणं भवति, पूर्णा प्रपन्नता भवति, तदा कार्यं सिद्धं भवति। भगवद्गीतायाम् अर्जुनस्यापि समर्पणम् आसीत्, किन्तु समर्पणानन्तरमपि मध्ये मध्ये बुद्धिः आगच्छति। नान्यथा द्वितीय अध्याये सः वदति, शिष्यस्तेऽहं शाधिमां त्वां प्रपन्नम्। किन्तु पुनः मध्ये स्वबुद्धिं प्रेरयति, बुद्ध्या तर्कं करोति भगवता सह, श्रीकृष्णेन सह। 11 अध्याये सः पुनः वदति, मोहोऽयं विगतो मम। तर्हि 11 अध्याये यः मोहः विगतः निर्गतः, पुनः 18 अध्याये किमर्थम् अर्जुनेन उक्तं, नष्टो मोहः स्मृतिर्लब्धा त्वत्प्रसादान् मयाच्युतः, सितोऽस्मि गतसन्देहः करिष्ये वचनं तव इति। किमर्थम्?
अष्टादशेऽध्याये अर्जुनेन यः श्लोकः उच्चारितः तस्मिन् समये पूर्णं भवति यदिदानीम् एतस्य बुद्ध्या समर्पणं न अपितु बुद्धेः समर्पणं वर्तते। इतः परं मम मतिः मध्ये न आगमिष्यति। यथा त्वं कथयिष्यसि तथैव भविष्यति। करिष्ये वचनं तव। अत्र करिष्ये इति आत्मनेपदं प्रयुक्तं तेन। आत्मनः समर्पणं भवति। आत्मसमर्पणम् अर्थात् आत्मनः समर्पणम्। अतः तत्र आत्मनेपदी प्रयोगः वर्तते। तर्हि एवं प्रकारेण अत्रापि उक्तं यदा अस्माकं बुद्धिः स्थिरा भवति कुत्र हृदि तदा ध्यानमार्गः प्रशस्तः भवति। ध्यानावस्थायाम् अपि यदि अस्माभिः बुद्ध्याः प्रयोगः क्रियते मनसि एव तर्काः चलन्ति यदि भगवान् मिलिष्यति चेत् अहम् एवं प्रकारेण कथयिष्यामि इयं याचना एका वर्तते एतत् कार्यं साधनीयमस्ति इयं प्रार्थना मन्दिरं गत्वा कर्तव्या वर्तते एतत् कार्यं समापयतु इति वक्तव्यमस्ति एवं प्रकारेण ध्यानावस्थायामपि चर्चा चलति। तर्हि सा चर्चा कयोर्द्वयोर् वर्तते। बुद्धिः चर्चां करोति हृदयेन सह। हृदयस्य स्वभावः नास्ति चर्चां कर्तुं। स केवलं शान्तभावेन मौनेन समर्पणेन त्यागेन सर्वं निगदति सर्वं कथयति तस्य तावदेव कार्यं वर्तते। अर्थात् पूर्णं समर्पणम् आत्मसमर्पणं यथा बलिना कृतं सर्वस्वात्मनिवेदने बलिरभूत् कृष्णाप्तिरेषां फलम्। अर्थात आत्मसमर्पणं कीदृशं भवति यथा बलिः। नवधा भक्तिः वर्तते तासु भक्तिषु एका भक्ति आत्मसमर्पण भक्ति वर्तते। या भक्ति एकवारमेव कर्तव्या भवति। वारं वारम् आत्मसमर्पणं क्रियते चेत् एतस्य तात्पर्यं किं भवति अद्य मया आत्मसमर्पणं कृतं पुनः श्वः अपि आत्मसमर्पणं करोमि चेत् यद् आत्मसमर्पणं प्रथमे दिवसे कृतं तदेव पुनः स्वीक्रियते द्वितीय दिवसे पुनः तदेव आत्मसमर्पणं पुनः क्रियते तथा न भवति। तत्तु एकवारमेव भवति। अन्याः सर्वाः भक्तयः वारं वारं कर्तुं शक्यते। श्रवणं वारं वारं कर्तव्यम्। एकवारं श्रुत्वा ज्ञानं दृढं न भवति वारं वारं श्रोतव्यं भवति। श्रवणं कीर्तनमपि वारं वारं कर्तव्यं भवति। एकस्मिन् दिवसे कीर्तनं कृतं मया सम्पूर्णस्य जीवनस्य इदानीं कीर्तनं सञ्जातम् अतः द्वितीय दिवसे पुनः आवश्यकता नास्ति इति न। कीर्तनमपि प्रतिदिनं कर्तव्यम्। कोऽयं विषयः नवधा भक्तिः तत्र का भक्ति कतिवारं कर्तव्या। तर्हि द्वे एव भक्ति तादृशी स्तः ये एकवारमेव कर्तव्या भवति। श्रवणं वारं वारं श्रवणं कीर्तनं वारं वारं श्रवणं कीर्तनं विष्णु स्मरणं भगवत् स्मरणं विभोः स्मरणं वारं वारं कर्तव्यं भवति। एकवारं समर्पणं भवति किन्तु वारं वारं स्मरणं भवति। यथा प्रह्लादस्मरणे तर्हि एकवारं समर्पणम् आत्मसमर्पणम् एकवारं किन्तु भगवत् स्मरणं वारं वारं कर्तव्यं। श्रवणं कीर्तनं विष्णु स्मरणं पादसेवनं भगवतः पादसेवनम् अर्थात् यथा लक्ष्मीः भगवतः पादपूजनं करोति वारं वारं कर्तव्यं भवति। एकवारं चरणसेवा कृता इदानीं चलिष्यति अहं गच्छामि तथा नास्ति। वारं वारं स्मरणं पादसेवनम् अर्चनं भगवदर्चनमपि वारं वारं कर्तव्यम्। अर्थात् अस्माकं गृहे यद् मन्दिरं भवति यद् देवगृहं भवति तत्र भगवतः अर्चनं पूजनं वारं वारं प्रतिदिनं विविधैः पदार्थैः विविधैः पुष्पैः कर्तव्यं भवति। यथा भगवतः साम्ब सदाशिवस्य अभिषेकः क्रियते चेत् इक्षुरसेन भवति नारिकेलजलेन भवति गंगाजलेन भवति दुग्धेन भवति रसेन भवति मधुना भवति पंचामृतेन भवति समुद्रजलेन भवति नदीनां जलेन भवति विविधैः पदार्थैः भगवदर्चनं प्रतिदिनम्
अर्चनं वन्दनं वन्दनमपि वारं वारं कर्तव्यं भवति। नमस्काराः पुनः पुनः कर्तव्याः। एकवारं प्रणामः कृतः इदानीं प्रणामस्य आवश्यकता नास्ति इति न, प्रणामः वारं वारं कर्तव्यः। अर्चनं वन्दनं पुनश्च दास्यं, दास्यभक्तिः इयम् एका भक्तिः तादृशी वर्तते, या भक्तिः अपि एकवारं भवति। सख्यं, सख्यभक्तिः अपि तादृशी वर्तते, वस्तुतः एकवारमेव कर्तव्या भवति, कारणम् एकेन सह अस्माकं सख्यं भवति। किन्तु कदाचित् तत्र अवसराः सन्ति, अन्यः अपि कश्चित् तादृशः आगतः येन सह अस्माकं सख्यं मैत्री च सञ्जाता चेत् विश्वामित्रवत् समग्रं विश्वं मम मित्रम् इति विश्वामित्रः, तर्हि तेन प्रकारेण कुत्रचित् कुत्रचित् अस्माकं सख्यं मैत्री भवति। अस्तु, किन्तु आत्मनिवेदनम् अत्र पुनरेकवारं कथयामि, दास्यभक्तिः आत्मनिवेदनभक्तिः इति एकवारमेव भवति। यथा हनुमता भगवतः श्रीरामचन्द्रस्य दास्यत्वं स्वीकृतम् एकवारमेव, तत्र एकवारमेव वक्तव्यं भवति, दासोऽहं तव केशव, हे केशव अहं तव दासः इति एकवारं वक्तव्यं भवति। मुहुर्मुहुर् वारं वारं तत्र वक्तुम् आवश्यकता नास्ति। मया स्वामित्वेन स्वीकृतिः कृता चेत् मम दासत्वं मया निवेदितं, पश्चात् कार्यं सम्पन्नं। तद्वत् आत्मनिवेदनं तत्कार्यमपि एकवारमेव भवति, तद् वारं वारं न भवति। अतः अत्र उक्तं, किमुक्तं, यत् बुद्ध्या समर्पणं कर्तव्यं नास्ति, बुद्ध्याः एव समर्पणं कर्तव्यमस्ति। तर्हि ध्यानमार्गः कदा सिद्धः भवति? यदा बुद्धिः चेतसि स्थिरा भवति, यदा बुद्धिः हृदि स्थिरा भवति, पश्चात् ध्यानमार्गः प्रशस्तः भवति। तत्र पुनः साधनानाम् आवश्यकता न भवति, पश्चात् साधनानाम् आवश्यकता न भवति। प्रारम्भकाले साधनानाम् आवश्यकता भवति, पश्चात् साधनायाः आवश्यकता भवति, साधनानाम् आवश्यकता न भवति। क्रियासिद्धि सत्त्वे भवति महतां नोपकरणे, अत्र उपकरण अर्थात् साधनं, पश्चात् उपकरणानाम् आवश्यकता न भवति। प्रारम्भदशायाम् एका स्थितिः भवति, यदा पञ्चपात्राणि भवन्ति वा पञ्चपात्रं भवति चेत् सन्ध्या भवति। बहुभिः वर्षैः पञ्चपात्रैः अस्माभिः सन्ध्या क्रियते, पश्चात् एका अवस्था सन्न्यस्ताश्रमे तादृशी आगच्छति यदा साधनानाम् आवश्यकता नास्ति, साधनायाः आवश्यकता भवति इति कृत्वा पश्चात् पात्राणि भवन्ति वा न भवन्ति, तथापि कार्यं सिद्धं भवति। प्रारम्भदशायां तु विविधैः उपचारैः भगवदर्चनं पूजनं कर्तव्यं, पश्चात् भगवत्पादानां यादृशी स्थितिः वर्तते तादृशी स्थितिः आगच्छति चेत् मानसोपचार पूजया अपि कार्यं साधयितुं शक्यते। आत्मा त्वं गिरिजामति सहचरा प्राणा शरीरं गृहं पूजा ते विषयोपभोग रचना निद्रा समाधि स्थितिः संचारः पदयो प्रदक्षिण विधि स्तोत्राणि सर्वा गिरो यत् यत् कर्म करोमि तत्तदखिलं शंभो तवाराधनम्। एका इयं स्थितिः आगच्छति, पश्चात् विविधानाम् उपकरणानाम् आवश्यकता न भवति, तथापि साधना भवति। तर्हि साधनानाम् अर्थात् साधनस्य आवश्यकता नास्ति, साधनायाः आवश्यकता अस्ति। पश्चात् सा स्थितिः आगच्छति यदा बुद्धिः चेतसि हृदि स्थिरा भवति, पश्चात् सा अवस्था आगच्छति इति अत्र उक्तं। पश्चात् यथा अस्माभिः हस्ते जलमादाय एतद्वाक्यं यदा सहजतया उच्यते एवं च पात्रात् सहजतया जलं स्वीक्रियते तादृशी स्थितिः आगमिष्यति। अत्र उक्तं श्लोकेऽस्मिन् कराम्बुवत्, कर नाम हस्तः, अम्बु नाम जलं, यथा जले यथा हस्ते जलग्रहणं तद्वत् कार्यम् अति सरलं, चपलं न सरलं। पश्चात् एवं प्रकारेण सरलतया स्पष्टतया आत्मबोधः भविष्यति, अन्यः आयासः न कर्तव्यः भविष्यति। प्रारम्भदशायाम् आयासस्य आवश्यकता भवति, प्रयासस्य आवश्यकता भवति, स्थिरतायाः आवश्यकता भवति। यतो यतो निश्चरति मनश्चञ्चलमस्थिरं ततो ततो नियम्येत। प्रारम्भदशायाम् एतद् भवति, यत्र यत्र मनः गच्छति तत्र तत्र पृष्ठे पृष्ठे अस्माभिः गन्तव्यं, पुनः मनः गृहीत्वा आगन्तव्यं। कथनीयं, हे मनः अत्र स्थिरं भव, अत्र स्थिरं भव। यतो भगवद्गीतायां भगवता उक्तं यतो यतो निश्चरति मनश्चञ्चलम् अस्थिरं ततो ततो नियम्येत। ततः ततः अस्माभिः आनीय पुनः मनः एकस्मिन् स्थाने स्थापनीयं।
पश्चात् अभ्यासः भविष्यति, पश्चात् मनसे कथनीयं न भविष्यति, स्वयं मनः एकस्मिन् स्थाने स्थास्यति स्पष्टरूपेण। तर्हि अत्र उक्तं संशयादिरहितं कराम्बुवत्, पश्चात् संशयानां स्थानं नास्ति, पश्चात् संशयाः न भविष्यन्ति, संशयाः न भविष्यन्ति एवं प्रकारेण, अर्थात् तत्र स्थिरता आगमिष्यति विना आयासं, सर्वं सहजतया भविष्यति। यथा महापुरुषाः उपविश्य साधनां कुर्वन्ति, अस्माभिस्तु प्रारम्भदशायां ध्यानं क्रियते चेत् बहुषु विचारेषु नियन्त्रणं कर्तव्यं भवति, प्राणायामः कर्तव्यः, आसनानि कर्तव्यानि, पश्चात् कदाचित् मनः स्थिरं भवति, बुद्धिः स्थिरा भवति। किन्तु नित्याभ्यासः अस्ति, पश्चात् तादृशी स्थितिः आगच्छति, यदा स्थीयते मनः स्थिरं, बुद्धिः स्थिरा, साक्षात् झटिति। कारणं समर्पणम्, आत्मसमर्पणम् अस्ति इति कृत्वा इयं दशा आगच्छति, इयं स्थितिः आगच्छति। तर्हि अत्र भगवत्पादैः अनेन श्लोकेन तदुक्तं यत् ब्रह्मतत्त्वमसि भावयात्मनि इत्येतेषां 10 श्लोकानां मुहुर्मुहुरभ्यासः क्रियते चेत् इयं स्थितिः आगमिष्यति। कारणं स्वानुभवस्थितिः। अत्र इदं प्रकरणं स्वानुभवप्रकरणम् अस्ति, अतः एतस्मिन् विषये अनुभवः एव कर्तव्यः, न तु व्याख्यानम्। अस्तु, कालः सञ्जातः इति कृत्वा अनुभवं कर्तुमेव अवसरः वर्तते, व्याख्यानं कर्तुम् अवसरः नास्ति। तथापि एतत् सर्वम् अस्माभिः मनसा ध्यात्वा बहु शान्त्या बुद्ध्याः समर्पणं कृत्वा स्थेयं। द्वाभ्यां श्लोकाभ्यां सत्रमिदं भगवच्चरणयोः समर्प्यते। धर्मस्य विजयो भूयाद् अधर्मस्य पराभवः, प्राणिनां चैव सद्भावः भूयाद् विश्वस्य मङ्गलम्। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांतिः शांतिः शांतिः। ओम।